तेषं मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृतात्मजगृत्युदारेषां सदा व्युदयदा भवति प्रसन्ना धर्म्याणि देव सकलानि सदेव कर्मा नित्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्तुता हर्षि भीतिमशेषजन्तोः स्वस्तेः स्मृता मतिमतिवशुभां ददासी दारिद्रदुःखभयहारिणिपातन्या सर्वोपकारकरणाय सदार्दचित्ता येभिर्हते जगदुपेति सुखं तथेते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्यदिभं प्रयान्तु मद्वैतूनून्महितान् विनिहंसि देवि द्रष्ट्वेव किं न भवति प्रकरोति पस्म सर्वासुरानरसु यत्प्रहिणोऽसि शस्त्रं लोकान् प्रयान्तु रिपुवोऽपि हि शस्त्रपूता मतिर्भवति ते स्वपितेति साध्वी खड्गप्रभावनिकर शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागताभिरयमं सुमुदिन्दुखण्ड योग्याननं तवपि लोकयतां तदेतत् तेषं मता जनपदे धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृतात्मजगृत्युदार येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देव सकलानि सदेव कर्मा नित्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्कृता हर्षि भीतिमशेषजन्तोः स्वस्ते स्तुता मतिमतिवशुभां ददासि दारिद्रदुःखभयहारिणिपातधन्या सर्वोपकारकरणाय सदार्दचित्ता येभिर्हते जगतुपेति सुखं तथेते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगं यदिभं प्रयान्तु मद्वैतु नून्महितान् विनिहंसि देवी द्रष्ट्वेव किं न भवति प्रकरोति बस्म सर्वासुरानरसु यत्प्रहिणोऽसि शस्त्रम् लोकान् प्रयान्तु रिपुवोऽपि हि शस्त्रपूता ईथं मतिर्भवति ते स्वपितेति साध्वी खड्गप्रभावनिकर विस्फुरणेस्तथो ग्रहे शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागताभिरयमं सुमुदिन्दुखण्डयोग्याननं तवपि लोकयतां तदेतत् तेषं मता जनपदेषु जनानि तेषाम् तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृतात्मजगृत्युदारेषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देव सकलानि सदैव कर्मा नित्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु दुर्गे स्कृता हर्षि भीतिमशेषजन्तोः दन्या स्मृता करणाय ददासे चित्ता सर्वोपकारकरणाय सदार्दचित्ता येभिर्हते जगदुपेति सुखं तथेते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्यदिभं प्रयान्तु मद्वैतूनून्महितान् विनिहंसि देवि द्रष्ट्वेव किं न भवति प्रकरोति भस्म सर्वासुरा नरसु यत्प्रहिणोऽसि शस्त्रं लोकान् प्रयान्तु रिपुपि हि शस्त्रपूता मतिर्भवति ते साध्वी खड्गप्रभावनिकर दृशोऽसुराणाम् यन्नागता विरयमं सुमुदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् तेषं मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृतात्मजगृत्युदारा येषां सदा भवति प्रसन्ना धर्म्याणि देव सकलानि सदैव कर्मा नित्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्कृता हर्षि भीतिमशेषजन्तोः स्वस्ते स्तुता मतिमतीवशुभां ददासे दारिद्रदुःखभयहारिणिपातदन्या सर्वोपकारकरणाय सदार्दचित्ता ते भिर्हते जगदुपेति सुखं तथेते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्यदिमं प्रयान्तु मद्वैतु नून्महितान् विनिहंसि देवी द्रष्ट्वेव किं न भवति प्रकरोति नरसु सर्वासुरानरसु यत्प्रहिणोऽसि शस्त्रं लोकान् प्रयान्तु रिपुपि हि शस्त्रपूता ईथं मतिर्भवति ते स्वपितेति साध्वी खड्गप्रभावनिकर विस्फुरणेस्तथो ग्रहे शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागताविरयमं सुमुदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत्